తాము సన్నద్ధమైనటువంటి శుభక్షణాలలో అదిగో అమ్మ చిరునవ్వులతో కార్యాన్ని నిర్వహించుకుంటూ ఉన్నారు. పీతవస్త్రం సువర్ణాంగీం పద్మహస్తం గదాన్వితాం లక్ష్మీం ధ్యాయేత్వమంత్రేణ స భవేత్ పృథివీపతి. అథర్వణ రహస్యమనేటువంటి వేద విశేషంలో అమ్మవారి యొక్క స్వరూపాన్ని అభివర్ణిస్తూ చక్కగా అంటుంది. ఎవరైతే అత్యంత పవిత్రమైనటువంటి పసుపు వస్త్రాన్ని ధరించినటువంటి వాళ్ళై సువర్ణమయమైనటువంటి ఆభరణ విశేషాలతో సువర్ణాంగిగా ప్రకాశమానమై 2 హస్తాలలో పద్మాలను ధరించినటువంటిదై గదాయుధంతో కూడి ఎవరైతే ఉన్నారో అటువంటి లక్ష్మీదేవిని ఎవరు ధ్యానిస్తున్నారో లక్ష్మీ మంత్రం చేత అమ్మవారిని ఉపాసించినటువంటి వారు చక్కగా పృథివీపతి భూమిని పాలించేటువంటి మహారాజ పదవిని పొందుతారు అని అథర్వణ రహస్యం అంటోంది. అటువంటి ఆ మాతృమూర్తి పద్మావతీదేవి అదిగో తమ నిత్య తిరుకల్యాణ విశేషాన్ని ఈ ఫాల్గుణ మాస చల్లని శిశిర ఋతువులో నిర్వహించుకుంటూ ఉండగా చిరునవ్వులతో కూడినటువంటి వారై స్వామి ఆనంద నిలయుడు అద్భుత స్వరూపంతో ప్రత్యక్షమై సువర్ణ సింహాసనం మీద అమ్మవారి హస్తాన్ని అందుకోవడానికి తాను స్వయంగా ప్రకాశింపజేసినటువంటి పాంచరాత్ర ఆగమ విశేషాన్ని అనుసరించి వారు కార్యనిర్వహణనంతా కూడా సాక్షిభూతంగా దర్శిస్తూ ఉండగా మంగళతూర్య నాదాల మధ్య కైంకర్యపరులు విశ్వక్సేన ఆరాధనతో చక్కని అమ్మవారి కళ్యాణాన్ని నిర్వహిస్తూ ఉన్నారు. అమ్మా ఓ వందే లక్ష్మీం ప్రహసితముఖీం శుద్ధజాంబూనదాభాం తేజోరూపాం కనకవసనాం సర్వభుషోజ్వలాంగీం బీజాపూరం కనకకలశం హేమపద్మం దధానాం ఆద్యాం శక్తిం సకల జననీం విష్ణు అమాంక సంస్థం. అదిగో వేదమంత్ర విశేషాలతో సాగే కళ్యాణం దర్శించి అమ్మవారి అనుగ్రహం పొందుదాం. పద్మావతీ రమణ గోవింద ప్రాణం మయర్మణర్యజ్ఞనేర్వృత్తాపదాని సకోసుషే దేవాసోమాహికంసేర్మధుమనిష్యే మధుజనిష్యే మధుభక్ష్యామి మధువదిష్యామి మధుమదేందేవేభ్యో వాచముద్యాసకం శుశ్రూషేణ్యాం మనుష్యేభ్యస్తమ్మాదేవావంతు భాజీ పితరో న వదంతు వదవస్త్వా ప్రబృహంతు గాయత్రేణ ఛందసాగ్నే ప్రియం వాచముపేః ప్రబృహంతు త్రైర్భేణ ఛందసేంద్రస్య ప్రియం వాచముపేఖ్యాదిత్యాస్త్వా ప్రబృహంతు జాగతేన ఛందసా విశ్వేషాం దేవానాం ప్రియం వాచముపేః మాందాసుతే శుక్రమాధునోమి బంధనా సుగోదనా సునూతనా సురేషేషు మేషేషు శుక్రాసుతే శుక్రమాధో నోమి శుక్రంతే శుక్రేణ గృహామ్యహ్నరూపేణ సూర్యస్య రశ్మిభిః ఆత్మ్యనుగ్రహజుచ్యవద్విబోధారాసదస్యత రూపం వృషభస్య రోచతే బృహత్సామస్వామస్య పురోగా శుక్రస్య పురోగాః
यते सोमादाभ्यन्नामजागृभिदस्मै ते सोमाय स्वाहोषिक्त्वं देव सोमागत्तेर्छन्दसाग्ने प्रियं वाथो अभिवसि त्वं देव सोमत्रैष्टुभेन छन्दसेन्द्रस्य प्रियं वाथो अभिख्यस्मत्सखात् त्वं देव सोमजागतेन छन्दसा विश्वेषां देवानां प्रियं वाथो अभिख्यान प्राणयेतु परावतान्तरिक्षा दिवस्परी आयुः पृथिव्या अध्यमृतमसि प्राणायत्वा इन्द्राग्निमे वर्चः कृणुतां वर्चः सोमो बृहस्पतिः वर्चो मे विश्वे देवा वर्चो मे धत्तमश्विना दधन्वे वायधीमनुवोचत् ब्रह्माणि वेरुदते परिविश्वानि काव्यानेमिश्चक्रमिवाभवत् एतद्वा अपान्नामधेयं किं यदा धावामान्दासुते शुक्रमाधोमेत्यापामेव नामधेयेन गुह्येन दिवो वृष्टिमवरुन्धे शुक्रन्दे शुक्रेण गृह्णामीत्याहैतद्वा रूपं यद्रात्रि सूर्यस्य रश्मयो वृष्ट्यायि सतेन्न एव रूपेण सूर्यस्य रश्मिभिर्दिवो वृष्टिं चावयत्यास्मिन्नुग्रा अचुच्चवुरित्याह यथा गुहगं रूपं वृषभस्य रोचते बृहदित्याहैतद्वा अस्य गुहगं रूपं यद्वृष्टिरूपेणैव वृष्टिमवरुन्धे यत्ते सोमादाभ्यन्नामजागृहीत्याहैषः वै हविषा हविर्यजति योदाभ्यं गृहीत्वा सोमाय जुहोति परावा एतस्यायुः प्राणयेति योगं सङ्गृह्णात्यान प्राणयेतु रापतगित्याहायुरेव प्राणमात्मन्धत्ते मृतमसि प्राणाय त्वेति हिरण्यमभिव्यनित्यमृतं वै हिरण्यम् आयुः प्राणो मृतेनैवायुरात्मन्धत्ते समानं भवति सदायुः पुरुषस्तेन्द्रिया आयुष्येवेन्द्रिये प्रतिष्ठत्य उपस्पृशति भेदजं वा आपो भेदजमेव कुरुते वायुरसि प्राणो नाम राधिपत्ये पानं मेधाच्चक्षुरसि श्रोत्रं कामधातुराधिपत्य आजुर्मेधा रूपमसि वर्णो नाम बृहस्पतेराधिपत्ये प्रजां मेधा ऋतमसि सत्यन्नामेन्द्रस्याधिपत्ये क्षत्रं मेधा होतमसि भव्यन्नाम पितृणामाधिपत्ये पामोषधीनां गर्भन्धारतस्य त्वा व्योमनरतस्य त्वा विभोमनरतस्य त्वा विधर्मनरतस्य त्वा सत्यायतस्य त्वा ज्योतिषे प्रजापतिर्विराजमभस्यत्तया भूतं च भव्यं च सृजतामृभ्यस्तिरोदधात्तां च मदक्षुत्तमदावच्यत्तया वैदवत्ये कामानसजता यत्प्रस्तयो रक्ष्यन्ते प्रश्नेनेव ते कामानि यजमानो वरुन्धे प्राणो नामेत्याह प्राणापानावेवावरुन्धे चक्षुरशिस्रोत्रन्नामेत्याहायुरेवावरुन्धे रूपमशिवन्नो नामेत्याह प्रजामेवावरुन्ध रथमसि सत्यन्नामेत्याह क्षत्रमेवावरुन्धे भूतमसि भव्यन्नामेत्याह एतावद्वै पुरुषं परितस्तदेवावरुन्धरतस्य त्वाप्यमनैत्याहेयं वारतस्य व्योमेवामेवाभिजयत्य तस्य त्वा विभूमनैत्याहान्तरिक्षं वारतस्य विभूमान्तरिक्षमेवाभिजयत्य तस्य त्वा विधर्मण इत्याहौर्वारतस्य विधर्मदिवमेवाभिजयत्य तस्य त्वा सत्यायेत्याहजिशोभारतस्य सत्यं दिश एवाभिजयत्य तस्य त्वा ज्योतिरत्याह सुवर्गो वै लोकरतस्य ज्योतिः सुवर्गमेव लोकमभिजयत्येतावन्तो वै देवलोकाः स्थानेवाभिजयति सम्पद्यन्ते दशाक्षरा विराडन्नं विराज्येवान्नाद्ये प्रतिष्ठति देवा वै यज्ञेन नावारुन्धत तत्परेरवारुन्धत तत्पराणां परत्वं यत्परे भिक्यन्ते गदेव यज्ञेन नावरुन्धे तस्यावरुद्धेयं प्रथमं गृह्णाधीममेव तेन लोकमभिजयति यन्द्वितीयमन्तरिक्षं तृतीय अमुमेव तेन लोकमभिजयति यदेते भिक्यन्त येषां लोकानामभिजित्य
विजित्या उत्तरे सहस्रमुदोर्वाच्यन्ते विजित्यैवेमान् लोकान् पुनरिमं लोकं प्रत्यवरोहन्ति यत्पूर्वे स्वहस्तितः पराञ्च गृह्यन्ते तस्मादितः पराञ्च इमे लोका यदुत्तरे सहस्रमुदोर्वाञ्च गृह्यन्ते तस्मादमुदोर्वाञ्च इमे लोकास्तस्मादयादयां न लोकान् मनुष्या उपजीवन्ति ब्रह्मवादिना वदन्ति सत्यादभ्यवोषधयः सम्भवन्त्योषधयो मनुष्याणामन्नं प्रजापतिं प्रजा अनुप्रजागन्तमिति परानन्विति ब्रूयाद्यद्गृह्णाद्यद्भ्यस्तौषधीभ्यो गृह्णामीति तस्मादभ्यवोषधयः सम्भवन्ति गृह्णात्योषधीभ्यस्त्वा प्रजाभ्यो गृह्णामीति तस्मादौषधयो मनुष्याणामन्नं यद्गृह्णाति प्रजापतये गृह्णामीति तस्मात् प्रजापतिं प्रजा अनुप्रजायन्ते प्रजापतिर्देवासुरा न सृजत तदनु यज्ञो सृजत यज्ञं छन्दागं ते विश्वञ्चोऽप्यक्रामान् सुराननु यज्ञोपाक्रामद्यज्ञं छन्दागं ते देवा अमन्यन्तामेव इदमभूवन यद्वयज्ञस्मै ते प्रजापतिमुपाधावन् सोऽब्रवीत् प्रजापतिच्छन्दसां वीर्यमादाय तद्वप्रदास्यामीति स छन्दसां वीर्यमा दाय तदेभ्यः पाक्रामं छन्दागं यज्ञस्तदा देवा भवन् परासुराय एवं छन्दसां वीर्यं वेदाश्रावयास्रोषड्यजये जामहे वषट्कारो भवत्यात्मना परास्य भ्रातृव्यो भवति ब्रह्मवादिनो वदन्ति कस्मैकमध्वर्युराश्रावयतीति छन्दसां वीर्यायेति ब्रूयादेतद्वै वीर्यमाश्रावयास्रोषड्यजये जामहे वषट्कारो य एवं वेद स वीर्यैरेव छन्दोभिरक्षति यत्किञ्चार्चति इन्द्रो वृत्रमहन्नमेध्यन्तद्यद्यति न पावपदमेध्यं ददसकस्मादेन्द्रो यज्ञासक्तस्थातोरित्याहुरिन्द्रस्य वा एषा यज्ञजातनोः यज्ञस्तामेव तद्यजन्ते एवं वेदोपैनैयज्ञानमदि आयुर्दाहज्ञे हविजोतिषाणो हृतप्रतीको हृदयो निरेधि मधुचारुकव्यं विदेव पुत्रमभिरक्षतादिमम् आवृत्य देवा एतज्जवानोऽग्निभ्यः येन योषितङ्कृत्यासान्यत्रावतमवेत्यायुक्ताख्ये अभिषोजुषाण इच्छावाप्रथमवैश्यन्युजादाहुत्ये समयति नार्तिमार्च्छति यजमानो यत्कुसीदमप्रतीतं मयेन यमस्य बलिना चरामि इहैव सन्निरवदये तदेतत्तदग्ने अनृणो भवामि विश्वलोपविश्वदावश्यत्रासंज्ञः अग्धादेको हुतादेकः समसनादेकः तेन कृण्वन्तु भेदजगोण्डतस्थो वरेण्यम् अयन् नो भवता पुरस्सर्गस्फानोऽभिरक्षतु गृहाणामदभक्ति बहवो नो गृहासन् तत्त्वन्नो न भवत्पदमोज्जन्नो धेहि भद्रया पुनर्नो नष्टमागधि पुनर्नो रहिमागधि देवदग्निस्थानसहस्रपोषस्तेति देशनो रास्वाद्यादिको रागस्फोटको सुवीर्यको संवत्सरीरागस्वस्ते अग्नेर्वावयमय्ययमे कुसीदं वा एतद्यमस्य यजमान आदत्ते गलोडदेवीर्वेदिग्यशृणाति गजनपौष्य प्रजायात्येव बद्धमेन ममस्मिल्लोके नेनीयेन यत्कुसीदमप्रतीतं मयीत्युपौषति हैव सनयमं कुसीदं निर्वदाजाननस्तु वर्गं लोकमेति यदि मिश्रमि वदरेदञ्जलिनासक्तोऽन्पदाव्ये जुहुयादेशवाग्नि स्वानरागस्वदाव्यसेवैनग्यस्वदयत्यन्धां विधान्यामेकाष्टकाजामभूपञ्चतस्वरावं भक्त्वा प्रातरेतेन समुपौषेद्यदिदहते
पुण्यतमं भवति गतिनदहति पापसममेतेन हस्मवार्षगपुरा विज्ञानेन दीर्घदत्तमुपयन्ति यो वा उपद्रष्टारमुपश्रोतारमनुख्यातारं विद्वान् गजते सममुष्मिल्लोकयिष्टापूर्तेन गच्छते उपद्रष्टा वायुरुपश्रोतादित्योऽनुख्यातानि एवं विद्वान् गजते सममुष्मिल्लोकयिष्टापूर्तेन गच्छते यन्नो नभसा पुरयित्याहाग्निर्वै नभसापुरोऽग्निमेव ददाहैतन्मे गोपायेति सत्वन्नो नभदस्पदयित्याह वायुर्वै नभदस्पतिर्वायुमेव ददाहैतन्मे गोपायेति देवसर्गस्थानेत्याह सौवादित्यो देवः सर्गस्वानादित्यमेव ददाहैतन्मे गोपायेति चेतयुवानं परिवो ददामि तेन क्रीडन्ति चरथप्रियेण मानश्राप्तजनुषादुभागारागस्पोषेण समिषामधेम नमो महिम्न उत चक्षुषे ते मरुतां विदस्तदहं गृह्णामि अनुमन्यस्य सुगजायजामजुष्टं देवानामिदमस्तु हव्यं देवानामेष उपनाः आसीदपाङ्गर्भकोटधीशुन्यक्तः सोमस्य द्रप्समवृणीतपूषा बृहन्नद्रिरभवत्तदेशाम् पितावत्सानां वज्रघ्नजानामथो पितामहताङ्गर्धदानां वत्सो जरायुप्रतिभक्पीयूष आमिषामस्तु तमस्तरेतः वाङ्गावो गृणतराज्यागत्वागुणवन्तमरुतस्वर्गाः लक्ष्मन् क्षत्रस्य ककुभिदिश्च जानस्य तो न उग्रभजावसूनि यद्धेन वा एष वसुना यजते यस्सीतानि न क्रियन्त एष हत्वयि समृद्धेन यजते यस्सीतानि क्रियन्ते सूर्यो देवादिविषद्भ्यो धाता क्षत्रायायुः प्रजाभ्यः बृहस्पतिस्त्वा प्रजापतये ज्योतिष्मतीञ्जुहोतु यस्यास्ते हरितो गर्भोऽथो योनिर्हिरण्ययी अङ्गान्यकृताय सीतां देवैः समजीकमम् आवर्तनवर्तयति निवर्तनवर्तयेन्द्रनर्दबुध भूम्याश्च्युतस्रप्रतिशस्ताभिरावर्तया पुनः चितेभिनग्निकटलीं विजानिं विगवीण्यव हेमातरं च पुत्रं च विगर्भं च जरायु च अहिस्ते अस्तु बालिति पुरप्रप्सो विश्वरूप इन्दुः पवमानो धीर आनन्द्यगर्भम् एकपदी द्विपदी त्रिपदी चतुष्पदी पञ्चपदी षट्पदी सप्तपदी अष्टापदी भुवनानुप्रसदागस्वाहा महेज्यो पृथिवीजनयमै यज्ञामिमेक्षताम् विपदान्नो भरेमभिः इदमामास्ये हविप्रियमिन्द्रा बृहस्पति उक्थं मदस्य दस्यते अयं वां परिशिच्यते सोम इन्द्रा बृहस्पति चारुर्मदाय वीतये अस्मे इन्द्रा बृहस्पतिरयन्धत्तकौशदक्विणम् अष्टावन्तकौशहस्रिणम् बृहस्पतिर्न परिपादपश्चादतोत्तरस्मादधरादघायोः इन्द्रपुरस्तादतमध्यतो नः सखासखिभ्यो परिवक्ष्णोतु एते विश्वक्वातचोदासो अग्ने भामासस्सु जयसुजयश्चरन्ति त्वं रक्षासो दिव्यानवग्भावनावनन्ति त्वामग्ने मानुषीरीडते विसोहोत्राविदं विवीचिकरत्नधातमम् वहादन्दगौ सुभगविश्वदर्शदन्तु विस्मनसगौ सुगजन्धतस्तजाम् धातारदातनारगिमीशानो जगदस्पतिः तदा पूर्णेन वावनते धाता प्रजाया उत्तराजगीशे धातेदं विश्वं भुवनं यजान धाता पुत्रं यजमानाय दाता तस्माहु हव्यं हृतवद्विधेम धाता ददातनारगिं प्राचीं जीवातुमक्षिताम् अयं देवस्य धीमहि सुमतिगौ सत्यराधसः धाता ददातु दासुदेवसूनि प्रजागामाय मेधुषे दुरोणे तस्मै देवा अमृता संययन्तां विश्वे देवासो अदितिस्सजोषाः अरुणाज्ञानपतिर्गच्छन्ते वेषु भण्यताम् अग्निश्च हव्यवाहनो भवतां दासुषेमयः
अन्विदनमते त्वं मन्यासि सञ्चनः कृधि तत्त्वे दक्षायनो हि नो प्रणहायोगुंसितारिणः अनुमन्यतामनुमन्यमाना प्रजावन्तको नृगवक्षीयमानम् तस्यैव यगोहेण सीमापि भूमसानो देवी वासन्न गच्छतु यस्यामिदं प्रदिशि यद्विरोचतेन मतिं प्रतिभूषन्त्यायवः यस्या उपस्थ उर्वन्तरिक्षकोसानो देवी सुहवा यच्छतो राकामहगो सुहवागो सुष्टुति नूतनशुभका बोधतुत्मना सेव्यत्वस्सूच्याच्छिद्यमानया ददातु वीरगो ददाय मुक्त्यम् कास्ते राकेषु मदयस्सु पेशसोजाभिर्ददाति दासुषेवसूनि ताभिर्नाद्य सुमना उपागहि यात्रपोषको सुभगेरराणा श्रीवालिया सुवाणिः ओहो महगो सुभगा विद्युनामसमस्मिन् यज्ञे सुहवाञ्जो हवीमि सानो ददातु श्रवणं पितॄणां तस्यास्ते देवी हविता विधेमा ओहो देवानामृतस्य पत्नी हव्यानो अस्या हविषश्चिकेतु सन्दाशुषे किरतु भूरिवामं गायस्पोषञ्चिकितुषे ददातु व्यरुद्धं च समयति नाट्यमार्च्छति यजमानो भस्मनाभिसमोहति अथो अनयोर्वा ये जगद्भो नयोरेवैनन्दधाति यदवद्येदति तद्रेजकेत्यन्नावद्येत् वसोरालब्धस्य नावद्येत् पुरस्तान्नाभ्या अन्यदवद्येदुपरिष्टादन्यत् पुरस्तात् वैनाभ्यै प्राणोपरिष्टादपानो यावानेव पशस्तस्यावद्यति विष्णवेसि विष्टाय जुहोति यज्ञस्यातिरिच्यते यः पशोद्भूमाया पुष्टिस्तद्विष्णुस्य विष्टोतिरिक्त एवातिरिक्तं दधात्यतिरिक्तस्य साङ्ख्या अष्टाप्रोढ्यरण्यं दक्षिणाष्टापदीत्येषात्मानवमः पशोराप्त्या अन्तरकोश उष्टिशेनाविच्चितं भवत्येवमिव हि पशुरुल्बमिव चर्मेव मागुंसमिव
यावानेव पशुस्तमाप्त्वावरुन्धे कश्चेषा यज्ञे प्रायश्चित्ते क्रियत इष्ट्वावसीयान् भवति आवायो भूषशुचिभावनः सहस्रन्ते निगितो विश्ववारा उपोते अन्धो मध्यमजामिगश्च देवदधिषे पूर्वपेजम् आकोत्यैत्वा कामायत्वा समधे त्वा किडादे मनः प्रजापतये स्वाहा किडादे प्राणं वाजवे स्वाहा किडादे चक्षुसूर्याय स्वाहा किडादे श्रोत्रन्द्या वा पृथिवीभ्यः स्वाहा किडादे वाचको सरस्वत्यै स्वाहा तुरीया वसिनी वसासि सकृद्यत्वा मनसा गर्भ आशयत् वसात्वं वसिनी गच्छ देवान् सत्याः सन्तु यजमानस्य कामाः अयाजिरगिष्ठा पृथिव्याकुमसीदोर्ध्वान्तरिक्षमुपतिष्ठस्व दिविते बृहद्भाः तन्तुं तन्वन्रजसो भानुमन्विः ज्योतिष्मतः पथो रक्षधिया कृतान् अनुल्बणं विगतयोगो वामपो मनुद्भवजनयादैव्यञ्जनम् मनसा हविरसि प्रजापतेर्वर्णो गात्राणान्ते गात्रभाजो भूयास्मा इमे वै सहास्तान्ते वायुर्व्यवात्ते गर्भमदधातान्तकं सोमराजनयदग्निरग्रसदस एतं प्रजापतिराग्नेयमष्टाकपालमपश्यत्तन्निरवपत्ते नैवेनामग्नेरधि निरक्रीणात् तस्मादप्यन्यदेवत्यामालभमानाग्नेयमट्टाकपालं पुरस्तान्निर्वपेदग्नेरेवैनामधिनिष्क्रिया लभते यद्वायुर्व्यवात् तस्मात् वायव्यायदिमे गर्भमदधातान् तस्माद्यापृथिव्यायत्सोमप्राजनयदग्निरग्रसत तस्मादग्निशोमीय यदनयोर्वियत्योर्वागवदत्तस्मात् सारस्वती यत्प्रजापतिरग्नेरधिनिरक्रीणात् तस्मात् प्राजापत्या सा वायेषा सर्वदेवत्याय दजावसा वायव्यामालभेदभूतिकापो वायुर्वैक्षेपिष्ठा देवता वायुमेव स्वेन भागधेयेनोपधावति स एवैनं भोजिङ्गमयति वा पृथिव्यामालभेद प्रतिष्ठा कामो दिव एवास्ति पर्जन्यो वर्गति यस्यामोरधयोरहन्ति समर्थगमस्य सास्यं भवत्यग्निशोमीयामालभेदयः कामयेतान्नवानन्नादस्यामित्यग्निनैवान्नमवरुन्धे अन्नवानेवान्नादो भवति सारस्वतीमालभेदयैश्वरो वाचो सन्नाजन्नमदे त्वाग्वै सरस्वती सरस्वतीमेव स्वेन भागधेयेनोपधावति सैवास्मिन् प्राजापत्यामालभेदयः कामयेतानभिजितमभिजय यमिति प्रजापतिः सर्वा देवता देवताभिरेवानभिजितमभिजगति वायव्ययोपाकरोति वायोरेवीनामवरुध्यालभताकोत्तीत्वा कामागत्वेत्याह किराकारं जुहोति किराकारेण वै ग्राहम्या प्रसवरमन्ते प्रारण्या पतन्ति यत्किटाकारं जुहोति ग्राम्याणां पशूनां धृत्यैवर्यग्नो क्रियमाणे जुहोति जीवन्ति मे वीरागो सुवर्गं लोकं गमयति त्वन्तरीयावसरीवशास्याः देवत्रैवैनाङ्गमयति सत्याः सन्त यजमानस्य कामा इत्याहैष वै कामो यजमानस्य गजनात्त उदृचं गच्छति तस्मादेव माहाजासिरेत्याहैष्वेवैनान् लोकेषु प्रतिष्ठापयति दिविदे बृहद्भा इत्याह एवास्मै लोके ज्योतिर्दधाति तन्तुं तन्वन्रजसो भानुमन्विहीत्याहेमानेवास्मै लोकान् ज्योतिष्पदकरोत्यनुल्बणं वयतजो गृवामपयित्याहयदेव यज्ञमुल्बणं क्रियते तस्यैवैषा शान्तिर्मनर्भवनमित्याहमानव्यो वै प्रजास्ता एवाज्याः कुरुते मनसो हविरसीत्याह गात्राणान्ते गात्रभाजो भुजास्मेत्याह
आदिशमेवैतामासास्ते तस्यैवा एतस्या एकमेवा देवैतनयदालभ्यायामभ्रो भवति भ्रस्यादप्सुवा प्रवेशयेत् सर्वां वा प्रास्नीयाद्यदप्सु प्रवेशयेत्यज्ञमेव सङ्कुर्यात् सर्वामेव प्रास्नीयादिन्द्रियमेवात्मन्धत्ते संवत्सरसदसहस्रयाजिनो गृहमेधिनस्त एवैतया यजेरन्तेषामेवैषाप्ता चेत्तञ्च चित्तिश्चाकोदञ्च कोदिश्च विज्ञातञ्च विज्ञानञ्च मनश्च सक्परेश्च दर्शश्च पूर्णमासश्च बृहच्च रथन्तरञ्च प्रजापतिर्जयानिन्द्राय वृष्णे प्रायच्छदुग्रः पृतनाज्येषु तस्मै विशस्समनमन्तसर्वाः स उग्रः स हि हव्यो बभूव देवासुराः संयत्ता आसान् स इन्द्रः प्रजापतिमुपाधावत्तस्मा एताञ्जयान् प्रायच्छत्तानजुहोत्ततो वै देवा असुरानजयन् यदजयन्तज्जयानाञ्जयत्वज्ञस्पर्धमानेनैते होतव्या जयत्येवतां पृतनाम् अग्निर्भूतानामधिपतिः समावत्मिन्द्रो ज्येष्ठानां यमः पृथिव्या वायुरन्तरिक्षस्य सूर्यो दिवश्चन्द्रमा नक्षत्राणां बृहस्पतिर्ब्रह्मणो मित्रः सत्यानां वरुणोपागं समुद्रः श्रोत्यानामन्नगं साम्राज्यानामधिपतिः तन्मावतु सोमवोषधीनागं सविता प्रसवानागं रुद्रः पशूनां विष्णुपर्वतानां मरुदगणानामधिपतयस्ते मावन्तु पितरः पितामहा परे परे तथास्तदामहा इह मावताम् अस्मिन् ब्रह्मण्यस्मिन् क्षत्रे स्यामादिश्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहूत्याम् देवा वै यज्ञे कुर्वत तदसुरा कुर्वत ते देवाय दानभ्यादानानपश्चन्दानभ्यादन्वता यद्देवानाहं कर्माधीराध्यतसुराणान्नदाध्यतयेन कर्मणे चेत्तत्र होतव्यारुद्धात्येन कर्मणा यद्विश्वे देवास्तमभवन्तस्मादभ्यादानावैश्वदेवाय प्रजापतिर्जयान् प्रायच्छत्तस्माद्ययाप्राष्ट्रभृद्भिराष्ट्रमाददतद्राष्ट्रभृ राष्ट्रभृत्वन्ते देवाभ्यादानैरसुरानभ्यादन्वद जयैरजयन् राष्ट्रभृद्भिराष्ट्रमाददत यद्देवाभ्यादानैरसुरानभ्यादन्वद तदभ्यादानामभ्यादानत्वयैरजयन् तद्जयानाञ्जयत्वयद्राष्ट्रभृद्भिराष्ट्रमाददत तद्राष्ट्रभृतागो राष्ट्रभृत्वन्ततो देवा भवन्परासुराय भ्रातृव्यवान् सदेताञ्जुभुजादभ्यादानेरेव भ्रातृजादभ्यादनुदे जयति राष्ट्रवृद्धिराष्ट्रमादत्ते भवत्यात्मना परास्य भ्रातृव्यो भवति निर्गन्धर्वस्तस्य औषधयोत्सरसवोर्जो नाम सहितं ब्रह्मा क्षत्रं वा तथा इदं ब्रह्म क्षत्रं वा तस्मै स्वाहा स्वाहा जगौहितो विश्वदामा सूर्यो गन्धर्वस्तस्य मरीचयो शरद आयुवस्य सोम्नश्रोत्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो भेगुर्या भज्यस्सु भन्नागत्यो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तवा प्रजापतिर्विश्वकर्माणो गन्धर्वस्तस्य क्षावान्यप्सरसो वह्नयर्षिरो विश्वव्यजावातो गन्धर्वस्तस्यापो अप्सरसो मुदा भुवन पते यस्य तापुपरिगृहाय च सरोरास्वाद्यानिको नागस्फोटकं सुवेद्यकं संवत्सरेणागस्वस्ते
परमेष्ठ्यधिपतिर्मृत्युर्गन्धर्वस्तस्य विश्वमप्सरसो भुवस्सुक्षितिर्भद्रकच्चवर्वान् पर्जन्यो गन्धर्वस्तस्य विद्युतो अप्सरसो रुचो दूरे हेतिरमृडयो मृत्युर्गन्धर्वः प्रजा अप्सरतो भैरवश्चारुकृपणकाशी कामो गन्धर्वस्तस्याधयो अप्सरसो जयन्तेर्नाम सहितं ब्रह्म क्षत्रं वादो इदं ब्रह्मा क्षत्रं वान्तु तस्मै स्वाहा ताभ्यः स्वाहा सनभुवनस्य पतेस्य स भुवरिगृहाय च परब्रह्मणेऽस्मै क्षत्राय महि शर्म यच्छा राष्ट्रकामाय होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रेणैवास्मै राष्ट्रमवरुन्धे राष्ट्रमेव भवत्यात्मने होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रं प्रजा राष्ट्रं वसवो राष्ट्रं यच्छ्रेष्ठो भवति राष्ट्रेणैव राष्ट्रमवरुन्धे वसिष्ठस्य बाणानां भवति ग्रामकामाय होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रेणैवास्मै सजातानवरुन्धे ग्रामी श्रेयो वसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्माकस्तेजस्वानादभक्तिस्तपन्नभिदपन्ने रोचनो रोचमानः शोभनः शोभमान कल्याणः
पुनेजुहोत्यशिदेवन एवास्मीर्जाता नवरुन्धेतगेनमवरुद्धा रथमुखवोजस्कामस्य होतव्या ओजो वीराट्टभृतवोजो रथवोजसैवास्मा ओजस्वेव भवति यो राष्ट्रादिवभूतस्यात् तस्मै होतव्यायामन्धोऽस्य रथास्युस्तान् रोयाद्युङ्घमिति राष्ट्रमेवास्मै इदङ्क्याहुतयो वा एतस्याक्लुप्ता यस्य राष्ट्रा कल्पते स्वरथस्य दक्षिणं चक्रं प्रवृत्य नाडीमभिजुहुयादाहुतिरेवास्य कल्पयति नास्य कल्पमाना राष्ट्रमनुकल्पते ग्रामे संगत्ते होतव्या राष्ट्रं वैरा राष्ट्रभृतो राष्ट्रे खलु वायेते यायच्छन्ते ये सङ्ग्रामको संयान्ति यस्य पूर्वस्य जुह्वति स एव भवति जगजितकुं सङ्ग्रामान्धुकैत्मो भवत्यङ्गारा एव प्रतिवेष्टमाना अविद्यानामस्य सेना प्रतिवेष्टयन्ति यवन्माज्ये तस्मै होतव्या गन्धर्वाप्सरसो वा एतमुन्मादयन्ति यवन्माद्यत्येते खलु वै गन्धर्वाप्सरसो यद्रा प्रभृतस्तस्मै स्वाहादाभ्य स्वाहेति जुहोति तेनैवैनान् समयेत वैयक्रोध औदुम्बर आश्वत्थप्लाक्षजिति भवत्येते वै गन्धर्वाप्सरसाङ्ग्रहास्व एवैनान् पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति आराजनाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा అంగనకు నీవే అఖిల సామ్రాజ్యము అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము అంగనకు నీవే అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ సతి నిధానము అంగనకు నీవే అఖిల సామ్రాజ్యము కమలాల పానుపు కాంతకు నీ ఉరము ప్రమదపు నీ మనసు పాల జలధి కమలాల పానుపు కాంతకు నీ ఉరము ప్రమదపు నీ మనసు పాల జలధి అఖిల సామ్రాజ్యము సింగారరాయ నీకు శ్రీ